హలో టీఎన్జిఓస్ కాలనీ భక్తులకు మనవి, ఉదయపూట పూజ ప్రారంభం అవుతున్నది కావున భక్తులందరూ వేదిక దగ్గరికి రాగలరు. అది सुंदस्य कल्लोकजिकनिका लंबोदरस्य विकिटोदराजोगराधिपातोपगेतनाजक्ष बालचंद्रो गजानन वक्रतुंड सूर्यकर्णो हेरभस्कंदपूर्वजा अष्टावष्टोऽध्यायस्य न जायते अभ्यर्चितं सिद्ध्यर्थं पूजितो यस्यैवपि सर्वविघ्नैः तस्मै श्री महागणाधिपतये नमः. नमस्कारामि. ओम केशवाय स्वाहा, ओम नारायणाय स्वाहा, ओम माधवाय स्वाहा. मम उपाध्याय द्वारा परमेश्वर सर्वमुहूर्ते श्री महाविष्णुराज्ये प्रवर्तमानस्य आज ब्राह्मण द्वितीय प्रातः श्वेतवारे वयस्सु मंदिरे कलेगे ब्रह्मादेवी मूर्ति में भट्टवर्षे भट्टघंटे मेरु दक्षिण दिग्भागे श्रीशैल शीर्ष जपयसे गणपति विनायक देवता सन्निधौ अस्मिन् वर्तमानेन व्यवहारिक चान्द्रमानेन श्री क्रोधी नाम संवत्सरे दक्षिणायने वर्षं धूपात्रमासे शुक्लपक्षे शुभवासरे शुभयुक्तं शुभनक्षत्रे शुभयोगे शुभकरणे एवं विशेष विशिष्टायां श्रीमान् श्रीमता कौंडिन्य गोत्रोद्भवस्य सदानंद नामधेयस्य श्रीलता नामधेयस्य कंबाल गोत्रोद्भवस्य सदानंदारेड्डी ममता नामधेयस्य अक्षत्र गोत्रोद्भवस्य शंकरయ్య नामधेयस्य लता नामधेयस्य वंशी कृष्ण नामधेयस्य श्रावण नामधेयस्य हिंदू महर्षि नामधेयस्य दामोदर नामधेयस्य पुष्पलीला नामधेयस्य दिनेश नामधेयस्य झांसी नामधेयस्य अन्विता नामधेयस्य हर्षिता नामधेयस्य गोत्रोद्भवस्य रमेश नामधेयस्य संतोषिनी नामधेयस्य रामका नामधेयस्य मोदय नामधेयस्य श्रीवल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य संध्या नामधेयस्य अक्षय नामधेयस्य शशांक नामधेयस्य वनपाल गोत्रोद्भवस्य राघवरेड्डी नामधेयस्य लीला नामधेयस्य सूर्यारेड्डी नामधेयस्य स्वर्णा नामधेयस्य सुजित रेड्डी नामधेयस्य साई प्रदीप रेड्डी नामधेयस्य भरद्वाज गोत्रोद्भवस्य राजीव कुमार नामधेयस्य सरिता नामधेयस्य हर्षित कुमार नामधेयस्य सहकुटुंबस्य क्षेम धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थम इष्टकाम्यार्थ सिद्ध्यर्थम मनोवांఛ फलसिद्ध्यर्थम वरसिद्धि विनायक देवता पूजा करिष्ये. अंग
गंगे च सहिता सर्वे कलशामु समाश्रिताः गंगे च वेजे गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु आयान्तु देवपूजार्थं दुर्दशैकारक कलशोर्गेन पूजा द्रव्याणि सम्प्रोक्ष देवं सम्प्रोक्ष ओम गणानात्वा गणपतिगुं हवामि कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आरुष्कण्डूतिभिस्कीदसादनं श्री वरसिद्धि विनायक देवताय नमः प्राणप्रतिष्ठापनं श्री पूजयति भवं भवित पापाद विध्वंसा विचक्षण विघ्नांधकार भास्वन्तु विघ्नराजमहं भजे एकदन्तं सूर्यकर्ण गङ्गजवत्तं चतुर्भुजं पाशाङ्कुशधरं दैवध्याय सिद्धि विनायकम् उत्तम गणध्याय संपत्करं नमः ओम गणेशाय नमः पादौ पूजयामि ओम एकदन्ताय नमः कुंभौ पूजयामि ओम शूर्पकर्णाय नमः जाह्नवी पूजयामि ओम विघ्नराजाय नमः जगौ पूजयामि ओम आहुराय नमः गुरुं पूजयामि ओम भैरवाय नमः कटिं पूजयामि ओम लंबोदराय नमः उदरं पूजयामि ओम गणनाथाय नमः नाभिं पूजयामि ओम गणेशाय नमः हृदयं पूजयामि ओम वाचहस्ताय नमः हस्तौ पूजयामि ओम गणवक्त्राय नमः वक्त्रं पूजयामि ओम विघ्नान्त्रे नमः नेत्रं पूजयामि ओम शूर्पकर्णाय नमः कर्णौ पूजयामि ओम पादनेत्राय नमः ललाटं पूजयामि ओम सर्वेश्वराय नमः शिरः पूजयामि ओम विघ्नराजाय नमः सर्वाण्यङ्गानि पूजयामि गजाननाय नमः गणाध्यक्षाय नमः विघ्नराजाय नमः विनायकाय नमः भयमातुराय नमः विमुखाय नमः प्रमुखाय नमः सुमुखाय नमः शिवप्रियाय नमः श्रीघ्रकारिणे नमः शाश्वताय नमः बलवान्विताय नमः बलोद्धताय नमः ओम भक्तनिधे नमः भावगम्याय नमः भवात्मजाय नमः ओम अग्रगामिने नमः मंत्रकृतने नमः ओम चामीकरप्रभाय नमः सर्वाय नमः सर्वोपन्यास्याय नमः ओम सर्वगत्रे नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदाय नमः ओम सर्वसिद्धे नमः पंचहस्ताय नमः पार्वतीनन्दाय नमः पुत्रे नमः सुप्रदीप्ताय नमः सिंहदे नमः ओम सुराध्यक्षाय नमः सुरालिघ्नाय नमः महागणपते नमः मान्याय नमः महाकालाय नमः ब्रह्मवे नमः कुमारगुरवे नमः कुञ्जारसुरभञ्जनाय नमः कात्मने नमः कामिने नमः कवित्तफलप्रियाय नमः ब्रह्मचारिणे नमः ब्रह्मरूपिणे नमः महोदराय नमः मदोत्कटाय नमः महावीराय नमः मन्त्रिणे नमः मंगलसुस्वराय नमः सुप्रमदाय नमः यूयसे नमः यक्षकिन्नरसेविताय नमः गङ्गाशताय नमः गणाधीशाय नमः महाबलाय नमः हेरम्बाय नमः लंबजठराय नमः अश्वग्रीवाय नमः प्रथमाय नमः प्राज्ञाय नमः प्रमोदाय नमः ओम मोदकप्रियाय नमः गम्भीरनिरताय नमः वटवे नमः ज्योतिषे नमः अक्रान्तपदचित्रभवे नमः विष्णुप्रदाय नमः मङ्गलप्रदाय नमः नित्यरूपाय नमः पुराणपुरुषाय नमः पूर्णे नमः पुष्करोचित्तवारणाय नमः अग्रगण्याय नमः अग्रपूज्याय नमः अपाकृतपराक्रमाय नमः सत्यधर्मिणे नमः सख्ये नमः सारे नमः सरसामुदिते नमः महेशाय नमः विघ्नकरे नमः विघ्नहस्ते नमः विश्वनेत्रे नमः विराट्पते नमः श्रीपते नमः वाक्कृते नमः शृङ्गारिणे नमः आश्रितवत्सलाय नमः विशदाय नमः मणिमुखिमेखलाय नमः समस्तदेवतामूर्ते नमः सहिष्णवे नमः ब्रह्मविद्याकारभुवे नमः जीवों विष्णुवे नमः विष्णुप्रियाय नमः भक्तिजीविताय नमः विहितमन्मदाय नमः
ऐश्वर्यप्रदाय नमो विघ्नेश्वराय नमो महागणाधिपतये नमः नानाविधपरिमलमन्त्रपुष्पं समर्पयामि ओम दशांगं दुर्गलोकं सुगन्धिं मनोहरं उपासतनुमस्तुभ्यं प्राणवरदोपवादोपमाग्रापयामि साज्यं त्रिवर्ग संयुक्तम् उपमाग्रापयामि साज्यं त्रिवर्ग संयुक्तं प्राणमङ्गलं देवं सर्वैर्नाद्योतितं मया प्राणमङ्गलं देवं ईश्वरपुत्रा नमोऽस्तुते दीपं दर्शयामि दीपचरा కొబ్బరికాయలు కొట్టినట్టు सुगान्धं सुकृतां शैवभयदगां कृतपासितां नैवेद्यं गृहतां देवजनमुचिते प्रकल्पितां भक्ष्यं भोज्यं जलेन च चूषं पानीयमेव चेतन्त्वान् नैवेद्यं ॐ नारिकेलसहितं अवसरं समर्पयामि मध्यमध्यपानीयं समर्पयामि हस्तप्रक्षालने पादप्रक्षालने ताचमन्यं समर्पयामि ॐ पूजे फल समायुक्तं नागवल्ली दलनितं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलं समर्पयामि श्री वरसिद्धि विनायकदेवताभ्यः नमः ताम्बूलं समर्पयामि ओम दाता प्रस्ताज्य मदाचार प्रविद्वां प्रियसदस्या तमेव विद्वान् हृदये भवति नान्यफलाय नाय विद्यते ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वसंभवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतत्परमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषतद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणमाग्नेयं विश्वात्मानं परायणं नारायण परब्रह्मतत्त्वं नारायण परः नारायण परज्योतिरात्मा नारायण परः यच्चगत्सर्वं दृश्यते श्रूयते वा अन्तर्गैश्च तत्सर्वं व्याप्य नारायणस्थिता अनन्तमव्ययं कविकं समुद्रेन्तं विश्वसम्भवं पद्मघोषप्रतीकाशकं हृदयं चाप्यतोमुखम् अधोनिष्ठ्याविदस्यान्ते नाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाजेश्वरायतरं महतो सौन्दर्यं शिलाविस्तुलं भज्य कोशसन्दीपं तस्यान्ते सुषरिकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये वाणिशिखा अणीयोट्वायवस्थितः नीलतो यदमध्यस्थादिज्योल्लेखेव भास्वर नीवारशोकवत्वन्मीपीताभास्वच्छनोपमा तस्या शिखाया मध्ये परमात्मायवस्थितः स ब्रह्मसचिवरस्येन्द्रसोषरस्पर्वस्वरात् ॐ राजाधिराजाय प्रसन्नसायिने नमो वयं वै श्रवणाय कूर्महे समे कामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ
प्रजापते तत्तदा बापो ज्योतिरसुमृतं ब्रह्मगोपुवस्सुवरोम् ॐ ईशानः सर्वविद्यानां सर्वभूतानां ब्रह्माधिपति ब्रह्मणाधिपति ब्रह्मा वस्तुतदा शिवो श्री वरसिद्धि विनायक जाता मंत्रपुष्पं समर्पयामि सत्कर्पूर दीपावली गीत सहित मंत्राराधन पुनीतम नीराजन पुरोहितम मंगलम माने चक्रवर्ती धनुजाय सार्वभौमाय मंगलम श्री वरसिद्धि विनायक देवताभ्यो नमः सुवर्ण मंगल नीराजन दर्शयामि దయచేసి భక్తులందరూ వేదిక దగ్గరికి వచ్చి హారతి తీసుకోగలరు. ఓం యానికా ఆత్మప్రదర్శన నమస్కారం చేయండి. యానిగాని పాపాని జన్మాంతర కృతాని తాని ప్రదర్శంతి ప్రదర్శన పదే పదే పాపో పాప కర్మాణం పాపాత్మ పాప సంభవాన్ త్రాహిమాం కృపయా దేవ శరణాగత వత్సల అన్యదా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష గణాధిప ఆత్మప్రదర్శన నమస్కారం శ్రీ వరసిద్ధి వినాయక దేవతాభ్యో నమః ఆత్మప్రదర్శన నమస్కారం సమర్పయామి. ఓం స్వస్తి.
Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. You know I'm addicted to you, and it's twisted, you've been gifted with the evil voodoo. Got me coming back for more, even when I've been screwed. Dolls full of pins, pierce my heart straight through. I got issues in my head, I like you in my bed, but you keep me on red. Oh, everything is like a test, I better not text or I'll come off desperate. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster out of my head, under my bed, thinking something out of my nightmares, standing right there. But if I lay down and I play dead and I stay dead, then will you get bored of killing me? So if I play dead, will you regret everything that you did, that you said? I don't think you understand what you're doing, and my heart's black and blue from the bruising. I feel like when I'm with you I'm losing. I feel like you think that this amusing, sitting there gaslighting and confusing. Was it me? Is it me? Am I deluded? I'm the one who's always sorry, the conclusion, even though I offer all of the solutions. I wish you loved me like I love you, it's stupid. When I'm alone with you I never feel lucid. I wish I wasn't struck by Cupid. I wish when I first saw you I knew this. When I'm with you I feel so useless, I feel diluted, my heart's been wounded. Silhouettes of you are like a taunt. Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. But if I lay down and I play dead and I stay dead, baby you'll get